ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। अथातः खुड्डाचतुष्पादम् अध्यायं व्याख्यास्यामः। इति अस्माह भगवान् आत्रेयः विषद्रव्याण्युपस्थाता रोगीपादचतुष्टयं गुणवत्कारणं ज्ञेयं विकारव्युपशान्तये विकारोधातुवैषम्यं साम्यं प्रकृतिरुच्यते सुखसन्नकमारोग्यं विकारो दुःखमेव च चतुर्णाभिषकादीनां सस्तानां धातु वैकृते प्रवृत्तिर्धातु साम्यार्था चिकित्सेत्यभिधीयते। श्रुते पर्यवदातत्वं बहुशो द्रष्टकर्मता दाक्ष्यं शौचम् इति ज्ञेयं विद्ये गुणचतुष्टयम् बहुता तत्र योग्यत्वम् अनेकविधकल्पना सम्पच्चेति चतुष्कोऽयं द्रव्याणां गुण उच्यते। उपचारघ्नता दाक्ष्यम् अनुरागश्च भर्तरि शौचं चेति चतुष्कोऽयं गुणः परिचरे जने स्मृतिर्निर्देशकारित्वम् अभीरुत्वम् अथापि च ज्ञापकत्वं च रोगाणाम् आतुरस्य गुणास्मृताः कारणं षोडशगुणं सिद्धोपादचतुष्टयं विज्ञाता शासिता योक्ता प्रदानं विषगत्र तु पक्तौ हि कारणं पक्तुर्यथा पात्रेन्धनानलाः विजेतुर्विजये भूमिश्चमुः प्रहरणानि च आतुराद्यास्तथा सिद्धौ पादाकारणसंहिताः विद्यस्यातश्चिकित्सायां प्रधानं कारणं विषक् मृद्दण्डचक्रसूत्राद्या कुम्भकाराद्रुते यथा नावहन्ति गुणं वेद्यात् ऋते पादत्रयं तथा गन्धर्वपुरवन्नाशं यद्विकारासुदारुणा यान्ति यच्चेतरे वृद्धिम् आशुपाय प्रतीक्षिणः सति पादत्रयेग्नाग्नौ विषजावत्र कारणं वरमात्माहुतोऽग्नेन न चिकित्सा प्रवर्तिता पाणिचाराद्यथा चक्षुरग्नानद्भीतभीतवत् नौर्मारुतवशेवाग्नौ विषक्चरति कर्मसु यद्रेच्छया समापन्नम् उत्तार्य नियतायुषं भिषङ्मानि निहन्त्याशु शतान्यनियतायुषां तस्माच्छास्त्रेऽर्थविज्ञाने प्रवृत्तौ कर्मदर्शने भिषक्चतुष्टये युक्तः प्राणाभिसर उच्यते। हेतौ लिङ्गे प्रशमने रोगाणाम् अपुनर्भवे ज्ञानं चतुर्विधं यस्य स राजार्होऽभिषक्तमः शस्त्रं शास्त्राणि सलिलं गुणदोषप्रवृत्तये पात्रापेक्षिण्यतः प्रज्ञां चिकित्सार्थं विशोधये
विद्या वितर्को विज्ञानम स्मृतिस्तत्परता क्रिया यस्यैते षड्गुणास्तस्य न साध्यम् अतिवर्तते। विद्या मतिः कर्म दृष्टि रभ्यासः सिद्धिराश्रयः। विद्या शब्दाभिनिष्पत्ता वलमेकैकमप्यतः। यस्य त्वेते गुणः सर्वे सन्ति विद्यादयः शुभा। स वैद्यशब्दं सद्भूतम् अर्हन् प्राणिसुखप्रदः। शास्त्रं ज्योतिः प्रकाशार्थं दर्शनं बुद्धिरात्मनः। ताभ्यां विषक्सुयुक्ताभ्यां चिकित्सन्नापराद्यते। चिकित्सिते त्रयः पादा यस्माद्विद्यव्यपाश्रयः। तस्मात् प्रयत्नम् आतिष्ठेत् विषक्स्वगुणसम्पदि। मैत्री कारुण्यमार्तेषु शक्ये प्रीतिरुपेक्षणम्। प्रकृतिस्थेषु भूतेषु विद्यवृत्तिश्चतुर्विधा। तत्र श्लोकौ विषज्जितं चतुष्पादं पादः पादश्चतुर्गुणः। विषक्प्रधानं पादेभ्यो यस्माद्विद्यस्तु तद्गुणः। ज्ञानानि बुद्धिर्ब्राह्मी च विषजाम्या चतुर्विधा। सर्वमेतच्चतुष्पादे खुड्डाके सम्प्रकाशितम्। इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने खुड्डाकचतुष्पादो नाम नवमोऽध्यायः। इति श्री धन्वन्तरि अर्पणम् अस्तु।